श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। श्री अदितिरुवाच। यज्ञेश यज्ञपुरुषाच्युततीर्थपाद तीर्थश्रवश्रवणमङ्गलनामधेय आपन्नलोकवृजिनोपशमोदयाद्य शं न कृधीश भगवन्नसि दीननाथ। विश्वाय विश्वभवनस्थितिसंयमाय स्वैरं गृहीतपुरुषक्तिगुणाय भूम्ने स्वस्थाय शश्वदुपबृंहितपूर्णबोध व्यापादितात्मतमसे हरये नमस्ते। आयुः परं वपुरभीष्टमतुल्यलक्ष्मीभ्यो भूरसा सकलयोगगुणास्त्रिवर्गः ज्ञानं च केवलमनन्त भवन्ति तुष्टात् त्वत्तो नृणां किमु सपत्नजयादिराशीः। इति श्रीमद्भागवतपुराणे अन्तर्गतं श्री अदितिकृत वामनस्तोत्रं सम्पूर्णम्।